శ్రీమాత్రే నమః. ఓం శ్రీ గురుభ్యో నమః. శ్రీ సౌందర్య లహరి 76 to 100 శ్లోకాస్. హర క్రోధ జ్వాలావలిభిరవలీఢేన వపుషా గభీరే తేనాభి సరసి కృత సంగో మనసి జహ సముత్తస్తౌ తస్మాత్ చలతనయే ధూమలతికా जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियाम् विमर्धातन्योन्यं कुचकलशयोरन्तर्गतम् तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतडबरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनगैस्तृट्यत इव चिरं ते मध्यस्य त्रिडिततडिनी तीरतरुणा समावस्थास्तें नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्य तटघटितकूर्वासबिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गा तलमिति वलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितितरपतिः पार्वती निजात् नितम्बाताचित्य त्वयि हरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं निदम्ब प्राग्भारस्तगयदि लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपडलीम् उभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पद्योः प्रणतिकटिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिको बाडमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नगाकृच्छत्मान सुरमकुटशाणैकनिशिताः श्रुतीनामूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्गेलितरवे मृषा कृत्वा गोत्रस्खलनमत वैलक्ष्यनमितं
ललाटे भर्तारं चरणकमले ताडयदि ते चिरादन्तः शल्यं दगनकृतम् उन्मूलितवता तुलाकोडिक्वाणैः किलिकिलितम् ईशानरिपुना हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिषु जन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रबदमपदं देवि विपदां कथं नीतं सद्भेः कठिनकमडी कर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायज्ञस्तं दृशति दयमानेन मनसा नकैर्नागस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण तदतां दरिद्रेभ्यो भद्रां श्रियमनिशम् अन्नाय ददतौ तदाने दीनेभ्यः श्रियमनिशम् आशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विहरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीव करणचरण षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते केलं भवनकलहंसा न जगति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित चलाता चक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्जत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवच्वच्चच्छाया घटितकपट प्रच्छतपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशतु फलशोभाकुचतटे वृषं तन्वी मध्ये मृदुरुरसि जारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचितरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अधस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तदा ह्येते नीता शतमकमुका सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरनिमाध्यापिरमराः कलध्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पदिः कैरविदनैः महादेवं हित्वा तव सति सदीनामचरमे कुचाभ्यामासङ्ग कुरवकतरोरभ्यसुलभः
गिरामाहुर्देवीं द्रुहिण गृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीम् अद्रितनयाम् तुरीया कापि त्वं दुरधिगम निस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मादः कथय कलितालक्तकरसं बिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकाणाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्क्यरचनाम् स्वगीयैरम्बोभिः त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् इति श्रीमत्परमहंस परिव्रजाकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवत्पादकृतौ सौन्दर्यलहरी सम्पूर्णा. श्रीमात्रे नमः.